ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानम् ज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः ईदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ति प्रलये न च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रहमहदियोनिर् अहं बीजप्रदपिता सत्वं रजस्तम इति गुणाप्रकृतिसम्भवाः निबध्नन्ते महाभावो देहे देहेन मव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चाणुभ रजोरागात्मकं विद्धि कृष्णा सङ्गः समुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध भारत सत्वं सुखे संजयति रजकर्मणि भारत ज्ञानमावृत्यतोत्तमप्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजस्सत्वं तमश्चैव तमः रजस्तथा सर्वद्वारेषु देहेऽस्मिन् उपजायते ज्ञानं यदा तदा विद्याद् विवृद्धं सत्वमित्युत लोभप्रवृत्तिरारम्भ कर्मणामशमस्पृहा रजशीतानि जायन्ते विवृद्धे भरतर्षव अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमशीतानि जायन्ते विवृद्धे कुरुनन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां अमलान् प्रतिपद्यते रजषी प्रलयन् गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुस्सद्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् अज्ञानन्तमसफलम् सत्पात् सञ्जायते ज्ञानम् रजसो लोभ एव च तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जगन्यगुणव्रतिस्था अतो गच्छन्ति तामसाः नान्यन् यदा दृष्टानुपश्यति गुणेभ्यश्च परं व्यते मद्भावं सोऽधिगच्छति गुणानि तान् देहि त्रिन् देह समुद्भवान् जन्म विमुक्तोमृतमश्नुते अर्जुन उवाचो कैर्लिङ्गैस्तृन्गुणानेतान् अतीतो भवति प्रभो किमाचारकथञ्चैतंिन्गुणानतिवर्तते श्रीभगवान् उवाच प्रकाशं च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीन वदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव यो वतिष्ठति निगते समदुःखसुखः समलोष्टाश्मकाञ्चनः समलोष्टाश्मकाञ्चनाः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागे गुणातितः स उच्यते माञ्चयोव्यभिचारेण भक्तियोगेन सेवते स गुणान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्या व्ययश्च शाश्वतस्य च धर्मस्य सुखसैकान्तिकस्य च हरि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषस्तु ब्रह्मविद्यायां योगशास्त्री श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु ॐ श्रीकृष्णार्पणमस्तु